श्रीगुरुभ्यो नमः। हरिः ओम्। श्रीवाराही सहस्रनामावलिः। ॐ वाराह्यै नमः। ॐ वामन्यै नमः। ॐ वामायै नमः। ॐ बगलायै नमः। ॐ वासव्यै नमः। ॐ वसवे नमः। ॐ वैदेह्यै नमः। ॐ वीरसुवे नमः। ॐ बालायै नमः। ॐ वरदायै नमः। ॐ विष्णुवल्लभायै नमः। ॐ वन्दितायै नमः। ॐ वसुधायै नमः। ॐ वस्यायै नमः। ॐ व्यात्तास्यायै नमः। ॐ वञ्चिन्यै नमः। ॐ बलायै नमः। ॐ वसुन्धरायै नमः। ॐ वीतिहोत्रायै नमः। ॐ वीतरागायै नमः। ॐ विहायस्यै नमः। ॐ सर्वायै नमः। ॐ खनिप्रियायै नमः। ॐ काम्यायै नमः। ॐ कमलायै नमः। ॐ काञ्चन्यै नमः। ॐ रमायै नमः। ॐ धूम्रायै नमः। ॐ कपालिन्यै नमः। ॐ वामायै नमः। ॐ कुरुकुल्लायै नमः। ॐ कलावत्यै नमः। ॐ याम्यायै नमः। ॐ आग्नेयै नमः। ॐ धरायै नमः। ॐ धन्यायै नमः। ॐ धर्मिण्यै नमः। ॐ ध्यानिन्यै नमः। ॐ ध्रुवायै नमः। ॐ धृत्यै नमः। ॐ लक्ष्म्यै नमः। ॐ जयायै नमः। ॐ तुष्ट्यै नमः। ॐ शक्त्यै नमः। ॐ मेधायै नमः। ॐ तपस्विन्यै नमः। ॐ वेधसे नमः। ॐ जयायै नमः। ॐ कृत्यै नमः। ॐ कान्त्यै नमः। ॐ स्वाहायै नमः। ॐ शान्त्यै नमः। ॐ दमायै नमः। ॐ रत्यै नमः। ॐ लज्जायै नमः। ॐ मत्यै नमः। ॐ स्मृत्यै नमः। ॐ निद्रायै नमः। ॐ तन्त्रायै नमः। ॐ गौर्यै नमः। ॐ शिवायै नमः। ॐ स्वधायै नमः। ॐ चण्ड्यै नमः। ॐ दुर्गायै नमः। ॐ अभयायै नमः। ॐ भीमायै नमः। ॐ भाषायै नमः। ॐ भामायै नमः। ॐ भयानकायै नमः। ॐ भूदारायै नमः। ॐ भयहायै नमः। ॐ भीरवे नमः। ॐ भैरव्यै नमः। ॐ भङ्गरायै नमः। ॐ भट्यै नमः। ॐ गुर्घुरायै नमः। ॐ घोषणायै नमः। ॐ घोरायै नमः। ॐ घोषिण्यै नमः। ॐ घोणसंयुतायै नमः। ॐ घनायै नमः। ॐ अघनायै नमः। ॐ गर्घरायै नमः। ॐ घोणयुक्तायै नमः। ॐ अघनासिन्यै नमः। ॐ पूर्वस्थितायै नमः। ॐ आग्नेयस्थितायै नमः। ॐ यातुस्थितायै नमः। ॐ याम्यस्थितायै नमः। ॐ वायव्यस्थितायै नमः। ॐ उत्तरस्थितायै नमः। ॐ वारुणस्थितायै नमः। ॐ ऐशानस्थितायै नमः। ॐ ऊर्ध्वस्थितायै नमः। ॐ अधःस्थितायै नमः। ॐ पृष्ठगायै नमः। ॐ दक्षगायै नमः। ॐ आग्रगायै नमः। ॐ वामगायै नमः। ॐ हृद्गायै नमः। ॐ नाभिगायै नमः। ॐ ब्रह्मरन्ध्रगायै नमः। ॐ अर्कगायै नमः। ॐ स्वर्गगायै नमः। ॐ पाताळगायै नमः। ॐ भूमिगायै नमः। ॐ ऐं नमः। ॐ श्रियै नमः। ॐ ह्रियै नमः। ॐ क्लीं नमः। ॐ तीर्थगत्यै नमः। ॐ प्रीत्यै नमः। ॐ धियै नमः। ॐ गिरे नमः। ॐ कलायै नमः। ॐ अव्ययायै नमः। ॐ ऋग्रूपायै नमः। ॐ यजुर्रूपायै नमः। ॐ सामरूपायै नमः। ॐ परायै नमः। ॐ पोत्रिण्यै नमः। ॐ उदुम्बरायै नमः। ॐ गदाधारिण्यै नमः। ॐ असिधारिण्यै नमः। ॐ शक्तिधारिण्यै नमः। ॐ चापधारिण्यै नमः। ॐ इषुधारिण्यै नमः। ॐ शूलधारिण्यै नमः। ॐ चक्रधारिण्यै नमः। ॐ अष्टिधारिण्यै नमः। ॐ जरत्यै नमः। ॐ युवत्यै नमः। ॐ बालायै नमः। ॐ चतुरङ्गबलोत्कटायै नमः। ॐ सत्यायै नमः। ॐ अक्षरायै नमः। ॐ निधये नमः। ॐ नेत्रे नमः। ॐ धात्रे नमः। ॐ पोत्रे नमः। ॐ परायै नमः। ॐ पटवे नमः। ॐ क्षेत्रज्ञायै नमः। ॐ कम्पिन्यै नमः। ॐ ज्येष्ठायै नमः। ॐ दुराधर्षायै नमः। ॐ धुरन्धरायै नमः। ॐ मालिन्यै नमः। ॐ मानिन्यै नमः। ॐ मात्रे नमः। ॐ माननीयायै नमः। ॐ मनस्विन्यै नमः। ॐ मदोत्कटायै नमः। ॐ मन्युकर्यै नमः। ॐ मनुरूपायै नमः। ॐ मनोजवायै नमः। ॐ मेधस्विन्यै नमः। ॐ मध्यरतायै नमः। ॐ मधुपायै नमः। ॐ मङ्गलायै नमः। ॐ अमरायै नमः। ॐ मायायै नमः। ॐ मात्रे नमः। ॐ आमयहर्यै नमः। ॐ मृडान्यै नमः। ॐ महिलायै नमः। ॐ नृत्यै नमः। ॐ महादेव्यै नमः। ॐ मोहहर्यै नमः। ॐ मञ्जवे नमः। ॐ मृत्युञ्जयायै नमः। ॐ अमलायै नमः। ॐ मांसलायै नमः। ॐ मानवायै नमः। ॐ मूलायै नमः। ॐ महारात्रै नमः। ॐ मदालसायै नमः। ॐ मृगाङ्कायै नमः। ॐ मेनकायै नमः। ॐ मान्यायै नमः। ॐ महिषज्ञै नमः। ॐ मदन्तिकायै नमः। ॐ मूर्छापहायै नमः। ॐ मोहापहायै नमः। ॐ वृषापहायै नमः। ॐ मोघापहायै नमः। ॐ मदापहायै नमः। ॐ मृत्यापहायै नमः। ॐ मलापहायै नमः। ॐ सिंहासनायै नमः। ॐ वृक्षाननायै नमः। ॐ महिषाननायै नमः। ॐ व्याघ्राननायै नमः। ॐ मृगाननायै नमः। ॐ क्रोडाननायै नमः। ॐ धुन्यै नमः। ॐ धरिण्यै नमः। ॐ धारिण्यै नमः। ॐ धेनवे नमः। ॐ धरित्रै नमः। ॐ धावन्यै नमः। ॐ धवायै नमः। ॐ धर्मध्वनायै नमः। ॐ ध्यानपरायै नमः। ॐ धनप्रदायै नमः। ॐ धान्यप्रदायै नमः। ॐ धराप्रदायै नमः। ॐ पापनाशिन्यै नमः। ॐ दोषनाशिन्यै नमः। ॐ रिपुनाशिन्यै नमः। ॐ व्याधिनाशिन्यै नमः। ॐ सिद्धिदायिन्यै नमः। ॐ कलारूपिण्यै नमः। ॐ काष्ठारूपिण्यै नमः। ॐ क्षमारूपिण्यै नमः। ॐ पक्षरूपिण्यै नमः। ॐ अहरूपिण्यै नमः। ॐ त्रुटिरूपिण्यै नमः। ॐ श्वासरूपिण्यै नमः। ॐ समृद्धायै नमः। ॐ सुभुजायै नमः। ॐ रौद्रै नमः। ॐ राधायै नमः। ॐ रागायै नमः। ॐ रमायै नमः। ॐ अरण्यै नमः। ॐ रामायै नमः। ॐ रतिप्रियायै नमः। ॐ रुष्टायै नमः। ॐ रक्षिण्यै नमः। ॐ रविमध्यगायै नमः। ॐ रजन्यै नमः। ॐ रमण्यै नमः। ॐ रेवायै नमः। ॐ रङ्किन्यै नमः। ॐ रञ्जिन्यै नमः। ॐ रमायै नमः। ॐ रोषायै नमः। ॐ रोषवत्यै नमः। ॐ रूक्षायै नमः। ॐ करिराज्यप्रदायै नमः। ॐ रतायै नमः। ॐ रूक्षायै नमः। ॐ रूपवत्यै नमः। ॐ रास्यायै नमः। ॐ रुद्राण्यै नमः। ॐ रणपण्डितायै नमः। ॐ गङ्गायै नमः। ॐ यमुनायै नमः। ॐ सरस्वत्यै नमः। ॐ स्वसवे नमः। ॐ मध्यै नमः। ॐ गण्डक्यै नमः। ॐ तुङ्गभद्रायै नमः। ॐ कावेर्यै नमः। ॐ कौशिक्यै नमः। ॐ पटवे नमः। ॐ कट्वायै नमः। ॐ उरगवत्यै नमः। ॐ चारायै नमः। ॐ सहस्राक्षै नमः। ॐ प्रतर्दनायै नमः। ॐ सर्वज्ञायै नमः। ॐ शाङ्कर्यै नमः। ॐ शास्त्रै नमः। ॐ जटाधारिण्यै नमः। ॐ अयोरदायै नमः। ॐ यावन्यै नमः। ॐ सौरभ्यै नमः। ॐ कुब्जायै नमः। ॐ वक्रतुण्डायै नमः। ॐ वधोद्यतायै नमः। ॐ चन्द्रपीडायै नमः। ॐ वेदवेद्यायै नमः। ॐ शङ्खिन्यै नमः। ॐ नीललोहितायै नमः। ॐ ध्यानातीतायै नमः। ॐ अपरिच्छेद्यायै नमः। ॐ मृत्युरूपायै नमः। ॐ त्रिवर्गदायै नमः। ॐ अरूपायै नमः। ॐ बहुरूपायै नमः। ॐ नानारूपायै नमः। ॐ नताननायै नमः। ॐ वृषाकपये नमः। ॐ वृषारूढायै नमः। ॐ वृषेस्यै नमः। ॐ वृषवाहनायै नमः। ॐ वृषप्रियायै नमः। ॐ वृषावर्तायै नमः। ॐ वृषपर्वायै नमः। ॐ वृषाकृत्यै नमः। ॐ कोदण्डिन्यै नमः। ॐ नागचूडायै नमः। ॐ चक्षुष्यै नमः। ॐ परमार्थिकायै नमः। ॐ दुर्वासायै नमः। ॐ दुर्गहायै नमः। ॐ देव्यै नमः। ॐ दुरावासायै नमः। ॐ दुरारिहायै नमः। ॐ दुर्गायै नमः। ॐ राधायै नमः। ॐ दुःखहन्त्रै नमः। ॐ दुराराध्यायै नमः। ॐ दवीयस्यै नमः। ॐ दुरावासायै नमः। ॐ दुष्प्रहस्तायै नमः। ॐ दुष्प्रकम्पायै नमः। ॐ दुरूहिण्यै नमः। ॐ सुवेण्यै नमः। ॐ रमण्यै नमः। ॐ श्यामायै नमः। ॐ मृगतापिन्यै नमः। ॐ व्याधितापिन्यै नमः। ॐ अर्घतापिन्यै नमः। ॐ उग्रायै नमः। ॐ तार्क्ष्यै नमः। ॐ पाशुपत्यै नमः। ॐ कौणव्यै नमः। ॐ कुणपासनायै नमः। ॐ कपर्दिन्यै नमः। ॐ कामकामायै नमः। ॐ कमनीयायै नमः। ॐ कलोज्ज्वलायै नमः। ॐ कासावहृते नमः। ॐ कारकान्यै नमः। ॐ कम्बुकण्ठ्यै नमः। ॐ कृतागमायै नमः। ॐ कर्कशायै नमः। ॐ कारणायै नमः। ॐ कान्तायै नमः। ॐ कल्पायै नमः। ॐ अकल्पायै नमः। ॐ कटङ्कटायै नमः। ॐ श्मशाननिलयायै नमः। ॐ भिन्नायै नमः। ॐ गजारूढायै नमः। ॐ गजापहायै नमः। ॐ तत्प्रियायै नमः। ॐ तत्परायै नमः। ॐ रायायै नमः। ॐ स्वर्भानवे नमः। ॐ कालवञ्चिन्यै नमः। ॐ शाखायै नमः। ॐ विशाखायै नमः। ॐ गोशाखायै नमः। ॐ सुशाखायै नमः। ॐ शेषशाखिन्यै नमः। ॐ व्यङ्गायै नमः। ॐ शुभाङ्गायै नमः। ॐ वामाङ्गायै नमः। ॐ नीलाङ्गायै नमः। ॐ अनङ्गरूपिण्यै नमः। ॐ साङ्गोपाङ्गायै नमः। ॐ सारङ्गायै नमः। ॐ शुभाङ्गायै नमः। ॐ रङ्गरूपिण्यै नमः। ॐ भद्रायै नमः। ॐ सुभद्रायै नमः। ॐ भद्राक्षै नमः। ॐ सिंहिकायै नमः। ॐ विनतायै नमः। ॐ अदित्यै नमः। ॐ हृद्यायै नमः। ॐ अवद्यायै नमः। ॐ सुपद्यायै नमः। ॐ गद्यप्रियायै नमः। ॐ पद्यप्रियायै नमः। ॐ प्रसवे नमः। ॐ चर्चिकायै नमः। ॐ भोगवत्यै नमः। ॐ अम्बायै नमः। ॐ सारस्यै नमः। ॐ शबर्यै नमः। ॐ नट्यै नमः। ॐ योगिन्यै नमः। ॐ पुष्कलायै नमः। ॐ अनन्तायै नमः। ॐ परायै नमः। ॐ साङ्ख्यायै नमः। ॐ सच्यै नमः। ॐ सत्यै नमः। ॐ निम्नगायै नमः। ॐ निम्ननाभ्यै नमः। ॐ सहिष्णवे नमः। ॐ जागृत्यै नमः। ॐ लिप्यै नमः। ॐ दमयन्त्यै नमः। ॐ दमायै नमः। ॐ दण्डायै नमः। ॐ उद्दण्डिन्यै नमः। ॐ दारदायिकायै नमः। ॐ दीपिन्यै नमः। ॐ दाविन्यै नमः। ॐ धात्रे नमः। ॐ दक्षकन्यकायै नमः। ॐ दम्यायै नमः। ॐ दरदे नमः। ॐ दाहिन्यै नमः। ॐ द्रविण्यै नमः। ॐ दर्व्यै नमः। ॐ दण्डिन्यै नमः। ॐ दण्डनायिकायै नमः। ॐ दानप्रियायै नमः। ॐ दोषहन्त्रै नमः। ॐ दुःखनाशिन्यै नमः। ॐ दारिद्र्यनाशिन्यै नमः। ॐ दोषदायै नमः। ॐ दोषकृते नमः। ॐ दोग्ध्रै नमः। ॐ दोहत्यै नमः। ॐ देविकायै नमः। ॐ अधनायै नमः। ॐ दर्वीकर्यै नमः। ॐ दुर्वलितायै नमः। ॐ दुर्युगायै नमः। ॐ अद्वयवादिन्यै नमः। ॐ चरायै नमः। ॐ अचरायै नमः। ॐ अनन्तायै नमः। ॐ वृष्ट्यै नमः। ॐ उन्मत्तायै नमः। ॐ कमलायै नमः। ॐ अलसायै नमः। ॐ तारिण्यै नमः। ॐ तारकान्तारायै नमः। ॐ परमात्मने नमः। ॐ अब्जलोचनायै नमः। ॐ इन्दवे नमः। ॐ हिरण्यकवचायै नमः। ॐ व्यवस्थायै नमः। ॐ व्यवसायिकायै नमः। ॐ ईशनन्दायै नमः। ॐ नद्यै नमः। ॐ नाग्यै नमः। ॐ यक्षिण्यै नमः। ॐ सर्पिण्यै नमः। ॐ वर्यै नमः। ॐ सुधायै नमः। ॐ सुरायै नमः। ॐ विश्वसहायै नमः। ॐ सुवर्णायै नमः। ॐ अङ्गदधारिण्यै नमः। ॐ जनन्यै नमः। ॐ प्रीतिभागेस्यै नमः। ॐ साम्राज्ञै नमः। ॐ संविदे नमः। ॐ उत्तमायै नमः। ॐ अमेयायै नमः। ॐ अरिष्टदमन्यै नमः। ॐ पिङ्गळायै नमः। ॐ लिङ्गधारिण्यै नमः। ॐ चामुण्डायै नमः। ॐ प्लाविन्यै नमः। ॐ हालायै नमः। ॐ बृहते नमः। ॐ ज्योतिषे नमः। ॐ उरुक्रमायै नमः। ॐ सुप्रतीकायै नमः। ॐ सुग्रीवायै नमः। ॐ हव्यवाहनायै नमः। ॐ प्रलापिन्यै नमः। ॐ नभस्यायै नमः। ॐ माधव्यै नमः। ॐ ज्येष्ठायै नमः। ॐ शिशिरायै नमः। ॐ ज्वालिन्यै नमः। ॐ रुच्यै नमः। ॐ शुक्लायै नमः। ॐ शुक्रायै नमः। ॐ शुचायै नमः। ॐ शोकायै नमः। ॐ सुख्यै नमः। ॐ भेक्यै नमः। ॐ पिक्यै नमः। ॐ बक्यै नमः। ॐ वृषदस्वायै नमः। ॐ नभोयोन्यै नमः। ॐ सुप्रतीकायै नमः। ॐ विभावर्यै नमः। ॐ गर्वितायै नमः। ॐ गुर्विण्यै नमः। ॐ गण्यायै नमः। ॐ गुरवे नमः। ॐ गुरुधर्यै नमः। ॐ गयायै नमः। ॐ गन्धर्व्यै नमः। ॐ गणिकायै नमः। ॐ गुन्द्रायै नमः। ॐ गारुड्यै नमः। ॐ गोपिकायै नमः। ॐ अग्रगायै नमः। ॐ गणेश्यै नमः। ॐ गामिन्यै नमः। ॐ गन्तायै नमः। ॐ गोपतये नमः। ॐ गन्धिन्यै नमः। ॐ गव्यै नमः। ॐ गर्जितायै नमः। ॐ गानन्यै नमः। ॐ गोनायै नमः। ॐ गोरक्षायै नमः। ॐ गोविदं गत्यै नमः। ॐ ग्राथिख्यै नमः। ॐ ग्रधिकृते नमः। ॐ गोष्ठ्यै नमः। ॐ गर्भरूपायै नमः। ॐ गुणेशिन्यै नमः। ॐ पारस्कर्यै नमः। ॐ पाञ्चनदायै नमः। ॐ बहुरूपायै नमः। ॐ विरूपिकायै नमः। ॐ वूहायै नमः। ॐ व्यूहायै नमः। ॐ दुरूहायै नमः। ॐ सम्मोहायै नमः। ॐ मोहहारिण्यै नमः। ॐ यज्ञविग्रहिण्यै नमः। ॐ यज्ञायै नमः। ॐ यायजूकायै नमः। ॐ यशस्विन्यै नमः। ॐ अग्निष्टोमायै नमः। ॐ अत्यग्निष्टोमायै नमः। ॐ वाजपेयायै नमः। ॐ षोडस्यै नमः। ॐ पुण्डरीकायै नमः। ॐ अश्वमेधायै नमः। ॐ राजसूयायै नमः। ॐ नाभसायै नमः। ॐ स्विष्टकृते नमः। ॐ बहवे नमः। ॐ सौवर्णायै नमः। ॐ गोसवायै नमः। ॐ महाव्रतायै नमः। ॐ विश्वजिते नमः। ॐ ब्रह्मयज्ञायै नमः। ॐ प्राजापत्यायै नमः। ॐ शिलायवायै नमः। ॐ अश्वक्रान्तायै नमः। ॐ रथक्रान्तायै नमः। ॐ विष्णुक्रान्तायै नमः। ॐ विभावसे नमः। ॐ सूर्यक्रान्तायै नमः। ॐ गजक्रान्तायै नमः। ॐ बलिभिदे नमः। ॐ नागयज्ञकायै नमः। ॐ सावित्र्यै नमः। ॐ अर्धसावित्र्यै नमः। ॐ सर्वतोभद्रवारुणायै नमः। ॐ आदित्यामयायै नमः। ॐ गोदोहायै नमः। ॐ गवामयायै नमः। ॐ मृगामयायै नमः। ॐ सर्पमयायै नमः। ॐ कालपिञ्जायै नमः। ॐ कौण्डिन्यायै नमः। ॐ उपनागाहलायै नमः। ॐ अग्निविदे नमः। ॐ द्वादशहस्वायै नमः। ॐ भूपांसवे नमः। ॐ सोमायै नमः। ॐ विधायै नमः। ॐ हनायै नमः। ॐ अश्वप्रतिग्रहायै नमः। ॐ बर्हिरथायै नमः। ॐ अभ्युदयायै नमः। ॐ बुद्ध्यै नमः। ॐ राजे नमः। ॐ सर्वस्वदक्षिणायै नमः। ॐ दीक्षायै नमः। ॐ सोमाख्यायै नमः। ॐ सविदाह्वयायै नमः। ॐ खठायनायै नमः। ॐ गोदोहायै नमः। ॐ स्वाहाकारायै नमः। ॐ तनूनपाते नमः। ॐ दण्डायै नमः। ॐ पुरुषायै नमः। ॐ मेधायै नमः। ॐ सेनायै नमः। ॐ वज्रायै नमः। ॐ ईशवे नमः। ॐ यमायै नमः। ॐ अङ्गिरसे नमः। ॐ कङ्कभेरुण्डायै नमः। ॐ चान्द्रायणपरायणायै नमः। ॐ ज्योतिष्ठोमायै नमः। ॐ गुदायै नमः। ॐ दर्शायै नमः। ॐ नन्द्याख्यायै नमः। ॐ पौर्णमासिकायै नमः। ॐ गजप्रतिग्रहायै नमः। ॐ रात्रे नमः। ॐ सौरभायै नमः। ॐ शाङ्कलायनायै नमः। ॐ सौभाग्यकृते नमः। ॐ कारीषायै नमः। ॐ बैदलायनायै नमः। ॐ रामठायै नमः। ॐ शोचिष्कार्यै नमः। ॐ नाचिकेतायै नमः। ॐ शान्तिकृते नमः। ॐ पुष्टिकृते नमः। ॐ वैनतेयायै नमः। ॐ उच्चाटनायै नमः। ॐ वशीकरणायै नमः। ॐ मारणायै नमः। ॐ त्रैलोक्यमोहनायै नमः। ॐ वीरायै नमः। ॐ कन्दर्पबलशातनायै नमः। ॐ शङ्खचूडायै नमः। ॐ गजच्छायायै नमः। ॐ रौद्राख्यायै नमः। ॐ विष्णुविक्रमायै नमः। ॐ भैरव्यै नमः। ॐ कवहाख्यायै नमः। ॐ अवबृधायै नमः। ॐ अष्टकपालकायै नमः। ॐ स्रौषट् नमः। ॐ वौषट् नमः। ॐ वषट्कारायै नमः। ॐ पाकसंस्थायै नमः। ॐ परिसृत्यै नमः। ॐ चयनायै नमः। ॐ नरमेधायै नमः। ॐ रत्नदानिकायै नमः। ॐ सौत्रामण्यै नमः। ॐ भारुन्दायै नमः। ॐ बार्हस्पत्यायै नमः। ॐ बलङ्गमायै नमः। ॐ प्रचेतसे नमः। ॐ सर्वसत्रायै नमः। ॐ गजमेधायै नमः। ॐ करम्भकायै नमः। ॐ हविस्संस्थायै नमः। ॐ सोमसंस्थायै नमः। ॐ पाकसंस्थायै नमः। ॐ गरुत्मत्यै नमः। ॐ सत्यायै नमः। ॐ सूर्यायै नमः। ॐ चमसायै नमः। ॐ सृचे नमः। ॐ स्रुवायै नमः। ॐ उलूखलायै नमः। ॐ मेक्षण्यै नमः। ॐ चपलायै नमः। ॐ मन्धन्यै नमः। ॐ मेढ्यै नमः। ॐ यूपायै नमः। ॐ प्राग्वंसायै नमः। ॐ कुञ्चिकायै नमः। ॐ रस्मये नमः। ॐ अंसवे नमः। ॐ दोभ्यायै नमः। ॐ वारुणोदायै नमः। ॐ पव्यै नमः। ॐ कुथायै नमः। ॐ आप्तोर्यामायै नमः। ॐ द्रोणकलशायै नमः। ॐ मैत्रावरुणायै नमः। ॐ अश्विनायै नमः। ॐ पात्नीवतायै नमः। ॐ मन्ध्यै नमः। ॐ हार्योजनायै नमः। ॐ प्रतिप्रस्थानायै नमः। ॐ शुक्रायै नमः। ॐ सामिधेन्यै नमः। ॐ समिधे नमः। ॐ समायै नमः। ॐ होत्रे नमः। ॐ अध्वर्यवे नमः। ॐ उद्गात्रे नमः। ॐ नेत्रे नमः। ॐ त्वष्ट्रे नमः। ॐ योत्रिकायै नमः। ॐ आग्निध्रायै नमः। ॐ अच्छावकायै नमः। ॐ अष्टावचे नमः। ॐ ग्रावस्तुते नमः। ॐ प्रतर्दकायै नमः। ॐ सुब्रह्मण्यायै नमः। ॐ ब्राह्मणायै नमः। ॐ मैत्रावरुणायै नमः। ॐ वारुणायै नमः। ॐ प्रस्तोत्रे नमः। ॐ प्रतिप्रस्थात्रे नमः। ॐ यजमानायै नमः। ॐ ध्रुवन्त्रिकायै नमः। ॐ आमिक्षायै नमः। ॐ पृषदाज्यायै नमः। ॐ हव्यायै नमः। ॐ कव्यायै नमः। ॐ चरवे नमः। ॐ पयसे नमः। ॐ जुहुते नमः। ॐ उपभृते नमः। ॐ ब्रह्मणे नमः। ॐ त्रय्यै नमः। ॐ त्रेतायै नमः। ॐ तरस्विन्यै नमः। ॐ पुरोडासायै नमः। ॐ पशुकर्षायै नमः। ॐ प्रोक्षण्यै नमः। ॐ ब्रह्मयज्ञिन्यै नमः। ॐ अग्निजिह्वायै नमः। ॐ दर्भरोमायै नमः। ॐ ब्रह्मशीर्षायै नमः। ॐ महोदर्यै नमः। ॐ अमृतप्रासिकायै नमः। ॐ नारायण्यै नमः। ॐ नग्नायै नमः। ॐ दिगम्बरायै नमः। ॐ ओङ्कारिण्यै नमः। ॐ चतुर्वेदरूपायै नमः। ॐ श्रुत्यै नमः। ॐ अनुल्बणायै नमः। ॐ अष्टादशभुजायै नमः। ॐ रम्भायै नमः। ॐ सत्यायै नमः। ॐ गगनचारिण्यै नमः। ॐ भीमवक्त्रायै नमः। ॐ महावक्त्रायै नमः। ॐ कीर्त्यै नमः। ॐ आकृष्णपिङ्गळायै नमः। ॐ कृष्णमूर्धायै नमः। ॐ महामूर्धायै नमः। ॐ घोरमूर्धायै नमः। ॐ भयाननायै नमः। ॐ घोराननायै नमः। ॐ घोरजिह्वायै नमः। ॐ घोररावायै नमः। ॐ महाव्रतायै नमः। ॐ दीप्तास्यायै नमः। ॐ दीप्तनेत्रायै नमः। ॐ चण्डप्रहरणायै नमः। ॐ जट्यै नमः। ॐ सुरभ्यै नमः। ॐ सौलभ्यै नमः। ॐ वीच्यै नमः। ॐ छायायै नमः। ॐ सन्ध्यायै नमः। ॐ आंसलायै नमः। ॐ कृष्णायै नमः। ॐ कृष्णाम्बरायै नमः। ॐ कृष्णसाङ्गिन्यै नमः। ॐ कृष्णवल्लभायै नमः। ॐ त्रासिन्यै नमः। ॐ मोहिन्यै नमः। ॐ द्वेष्यायै नमः। ॐ मृत्युरूपायै नमः। ॐ भयापहायै नमः। ॐ भीषणायै नमः। ॐ दानवेन्द्रज्ञै नमः। ॐ कल्पकर्यै नमः। ॐ क्षयङ्कर्यै नमः। ॐ अभयायै नमः। ॐ पृथिव्यै नमः। ॐ साध्यै नमः। ॐ केशिन्यै नमः। ॐ व्याधिहायै नमः। ॐ जन्महायै नमः। ॐ अक्षोभ्यायै नमः। ॐ आह्लादिन्यै नमः। ॐ कन्यायै नमः। ॐ पवित्रायै नमः। ॐ रोपिण्यै नमः। ॐ शुभायै नमः। ॐ कन्यादेव्यै नमः। ॐ सुरादेव्यै नमः। ॐ भीमादेव्यै नमः। ॐ मदन्तिकायै नमः। ॐ शाकम्भर्यै नमः। ॐ महाश्वेतायै नमः। ॐ धूम्रायै नमः। ॐ धूम्रेश्वर्यै नमः। ॐ ईश्वर्यै नमः। ॐ वीरभद्रायै नमः। ॐ महाभद्रायै नमः। ॐ महादेव्यै नमः। ॐ महासूर्यै नमः। ॐ श्मशानवासिन्यै नमः। ॐ दीप्तायै नमः। ॐ चितिसंस्थायै नमः। ॐ चितिप्रियायै नमः। ॐ कपालहस्तायै नमः। ॐ खट्वाङ्ग्यै नमः। ॐ खड्गिन्यै नमः। ॐ शूलिन्यै नमः। ॐ हल्यै नमः। ॐ कान्तारिण्यै नमः। ॐ महायोग्यै नमः। ॐ योगमार्गायै नमः। ॐ युगग्रहायै नमः। ॐ धूम्रकेतवे नमः। ॐ महास्यायै नमः। ॐ आयुषे नमः। ॐ युगानां परिवर्तिन्यै नमः। ॐ अङ्गारिण्यै नमः। ॐ अङ्कुशकरायै नमः। ॐ घण्टावर्णायै नमः। ॐ चक्रिण्यै नमः। ॐ वेताल्यै नमः। ॐ ब्रह्मवेताल्यै नमः। ॐ महावेतालिकायै नमः। ॐ विद्याराज्ञै नमः। ॐ मोहराज्ञै नमः। ॐ महाराज्ञै नमः। ॐ महोदर्यै नमः। ॐ भूतायै नमः। ॐ भव्यायै नमः। ॐ भविष्यायै नमः। ॐ साङ्ख्यायै नमः। ॐ योगायै नमः। ॐ तपसे नमः। ॐ दमायै नमः। ॐ अध्यात्मायै नमः। ॐ अधिदेवायै नमः। ॐ अधिभूतायै नमः। ॐ अंसायै नमः। ॐ घण्टारवायै नमः। ॐ विरूपाक्षै नमः। ॐ शिखिविदे नमः। ॐ श्रीचयप्रियायै नमः। ॐ खड्गहस्तायै नमः। ॐ शूलहस्तायै नमः। ॐ गदाहस्तायै नमः। ॐ महिषासुरमर्दिन्यै नमः। ॐ मातङ्ग्यै नमः। ॐ मत्तमातङ्ग्यै नमः। ॐ कौशिक्यै नमः। ॐ ब्रह्मवादिन्यै नमः। ॐ उग्रतेजसे नमः। ॐ सिद्धसेनायै नमः। ॐ जृम्भिण्यै नमः। ॐ मोहिन्यै नमः। ॐ जयायै नमः। ॐ विजयायै नमः। ॐ विनतायै नमः। ॐ कद्रवे नमः। ॐ धात्रै नमः। ॐ विधात्रै नमः। ॐ विक्रान्तायै नमः। ॐ ध्वस्तायै नमः। ॐ मूर्छायै नमः। ॐ मूर्छन्यै नमः। ॐ दमन्यै नमः। ॐ धर्मिण्यै नमः। ॐ दम्यायै नमः। ॐ छेदिन्यै नमः। ॐ तापिन्यै नमः। ॐ तव्यै नमः। ॐ बन्धिन्यै नमः। ॐ बाधिन्यै नमः। ॐ बन्धायै नमः। ॐ बोधातीतायै नमः। ॐ बुधप्रियायै नमः। ॐ हरिण्यै नमः। ॐ हारिण्यै नमः। ॐ हन्त्रै नमः। ॐ धरिण्यै नमः। ॐ धारिण्यै नमः। ॐ धरायै नमः। ॐ विसाधिन्यै नमः। ॐ साधिन्यै नमः। ॐ सन्ध्यायै नमः। ॐ सङ्गोपन्यै नमः। ॐ प्रियायै नमः। ॐ रेवत्यै नमः। ॐ कालकार्ण्यै नमः। ॐ सिद्ध्यै नमः। ॐ लक्ष्म्यै नमः। ॐ अरुन्धत्यै नमः। ॐ धर्मप्रियायै नमः। ॐ धर्मरत्यै नमः। ॐ धर्मिष्ठायै नमः। ॐ धर्मचारिण्यै नमः। ॐ युष्ट्यै नमः। ॐ ख्यात्यै नमः। ॐ सिनीवाल्यै नमः। ॐ कुह्यै नमः। ॐ ऋतुमत्यै नमः। ॐ नृत्यै नमः। ॐ त्वाष्ट्र्यै नमः। ॐ वैरोचन्यै नमः। ॐ मैत्र्यै नमः। ॐ नीरजायै नमः। ॐ कैटभेश्वर्यै नमः। ॐ भ्रमण्यै नमः। ॐ ब्राह्मण्यै नमः। ॐ भ्रामायै नमः। ॐ भ्रमर्यै नमः। ॐ भ्रामर्यै नमः। ॐ भ्रमायै नमः। ॐ निष्कळायै नमः। ॐ कलहायै नमः। ॐ नीतायै नमः। ॐ कौलाकारायै नमः। ॐ कळेबरायै नमः। ॐ विद्युज्जिह्वायै नमः। ॐ वर्षिण्यै नमः। ॐ हिरण्याक्षनिपातिन्यै नमः। ॐ जितकामायै नमः। ॐ कामृगयायै नमः। ॐ कोलायै नमः। ॐ कल्पाङ्गिन्यै नमः। ॐ कलायै नमः। ॐ प्रधानायै नमः। ॐ तारकायै नमः। ॐ तारायै नमः। ॐ हितात्मने नमः। ॐ हितभेदिन्यै नमः। ॐ दुरक्षरायै नमः। ॐ परब्रह्मणे नमः। ॐ महादानायै नमः। ॐ महाहवायै नमः। ॐ वारुण्यै नमः। ॐ व्यरुण्यै नमः। ॐ वाण्यै नमः। ॐ वीणायै नमः। ॐ वेण्यै नमः। ॐ विहङ्गमायै नमः। ॐ मोदप्रियायै नमः। ॐ मोदकिन्यै नमः। ॐ प्लवन्यै नमः। ॐ प्लाविन्यै नमः। ॐ प्लुत्यै नमः। ॐ अजरायै नमः। ॐ लोहितायै नमः। ॐ लाक्षायै नमः। ॐ प्रतप्तायै नमः। ॐ विश्वभोजिन्यै नमः। ॐ मनसे नमः। ॐ बुद्ध्यै नमः। ॐ अहङ्कारायै नमः। ॐ क्षेत्रज्ञायै नमः। ॐ क्षेत्रपालिकायै नमः। ॐ चतुर्वेदायै नमः। ॐ चतुर्भारायै नमः। ॐ चतुरन्तायै नमः। ॐ चरुप्रियायै नमः। ॐ चर्विण्यै नमः। ॐ चोरिण्यै नमः। ॐ चार्यै नमः। ॐ शाङ्कर्यै नमः। ॐ चर्मभैरव्यै नमः। ॐ निर्लेपायै नमः। ॐ निष्प्रपञ्चायै नमः। ॐ प्रशान्तायै नमः। ॐ नित्यविग्रहायै नमः। ॐ स्तव्यायै नमः। ॐ स्तवप्रियायै नमः। ॐ व्याळायै नमः। ॐ गुरवे नमः। ॐ आश्रितवत्सलायै नमः। ॐ निष्कळङ्कायै नमः। ॐ निरालम्बायै नमः। ॐ निर्द्वन्द्वायै नमः। ॐ निष्परिग्रहायै नमः। ॐ निर्गुणायै नमः। ॐ निर्मलायै नमः। ॐ नित्यायै नमः। ॐ निरीहायै नमः। ॐ निरघायै नमः। ॐ नवायै नमः। ॐ निरिन्द्रियायै नमः। ॐ निराभासायै नमः। ॐ निर्मोहायै नमः। ॐ नीतिनायिकायै नमः। ॐ निरिन्धनायै नमः। ॐ निष्कळायै नमः। ॐ लीलाकारायै नमः। ॐ निरामयायै नमः। ॐ मुण्डायै नमः। ॐ विरूपायै नमः। ॐ विकृतायै नमः। ॐ पिङ्गळाक्षै नमः। ॐ गुणोत्तरायै नमः। ॐ पद्मगर्भायै नमः। ॐ महागर्भायै नमः। ॐ विश्वगर्भायै नमः। ॐ विलक्षणायै नमः। ॐ परमात्मने नमः। ॐ परेशान्यै नमः। ॐ परायै नमः। ॐ पारायै नमः। ॐ परन्तपायै नमः। ॐ संसारसेतवे नमः। ॐ क्रूराक्षै नमः। ॐ मूर्छामुक्तायै नमः। ॐ मनुप्रियायै नमः। ॐ विस्मयायै नमः। ॐ दुर्जयायै नमः। ॐ दक्षायै नमः। ॐ धनुहन्त्रे नमः। ॐ दयालयायै नमः। ॐ परब्रह्मणे नमः। ॐ आनन्दरूपायै नमः। ॐ सर्वसिद्धिविधायिन्यै नमः। इति श्रीवाराहीसहस्रनामावलिः। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। स्वस्ति प्रजाभ्य परिपालयन्तां न्यायेन मार्गेण महीं महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं। लोकाः समस्ताः सुखिनो भवन्तु। सर्वे जनाः सुखिनो भवन्तु। समस्तसन्मङ्गलानि सन्तु। ॐ शान्तिः शान्तिः शान्तिः।